शिवानन्दलहरी श्लोकं 91 आद्या विद्याकृत्कदा निर्गदाशीत् विद्याकृत्याकृत्कदा तत्प्रसादात् सेवे नित्यं श्रीकरं तत्पदाब्जं भावे मुक्तेर्भाजनं राजमौले दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि सारं ततीयचरितं निधरां बिबन्धं गौरी च मामिकसमुद्धरसत्कटाक्षैः सोमकलाधरमौलौ कोमलघनगन्धरे मगामगसी स्वामिनी गिरिजानाते मामककृतयं निरन्तरं रमता सारसनाते नयने तावेव करौ स एव कृतकृत्यगयाये यौ वर्गं बदिदीक्षेते सदा च दस्या स्मरति अधिमृदुलौ मम चरणावधिकठिनं ते मनोभवानी च इति विचिकित्सां संयज कथमासीत्करोदता प्रवेशक दर्याङ्कुचेन निपृतं रपसा ताकृक्ष भक्तिशृङ्खलया पुरगरचरलालने कृतयमदेपं पदानसिन्यन्त्रैः प्रचरतपित प्रकल्पवृद्ध्या मदवानेशमनकरीकरीयात् परिगृह्य नयेन भक्तिरज्वा परमस्थानुपदं दृढं नयामुम् सर्वालङ्कारयुक्तां सरलमदपदयुतां साधु वृद्धां सुवर्णां षड्भे संस्तूयमानां शरसगुणायुतां लक्षितां लक्षणाट्याम् उद्यद्भूषविशेषमुपकथा विनयां द्योतमानातरेकां कल्याणीं देवगौरीप्रिय मम कविता कन्यकां त्वं कृकान इदं चेयुक्तं वा परमशिवकारुण्यजलते कदोदीर्यक्रूभं तव पदचिरोदर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ समयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योषि पुरतः सोऽस्त्रेणालमगं प्रवश्मि न मृषा देवा विरिञ्चातय सुध्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माघात्म्याग्रविचारणप्रकरणे धानादुषत्तोमवत् दूदा स्वां विदुरुत्तमोत्तमबलं सम्भोभवत्सेवकाः इति श्रीमत्परमहंस परिव्रजकाचार्यां श्रीमच्छङ्कराचार्य विरचित शिवानन्दलहरी स्तोत्रं समाप्तम्।